अन्तादिवच्च अन्तादिवच्च इति सूत्रेण किं भवति? अन्तादिवच्च इति सूत्रेण यः एकादेशः भवति तस्य पूर्वस्य अन्तवत् इतोपि परस्य आदिवत् भवति। आम् सत्यं। तर्हि तत्र अस्माभिः किम् उदाहरणं दृष्टमासीत्? अन्तादिवच्च इति सूत्रसहकारी शिवेरि। आम् सत्यं। तत्र एकारे अस्माभिः आङ्त्वम् आनीतमासीत्। अस्तु, अद्य अस्माकं भिन्नः विषयः अस्ति। एतत् प्रायः पररूपप्रकरणं समाप्तम् अस्माकं। पुनः अद्य दीर्घसन्धेः प्रकरणम् आरभते। मया किञ्चित् सूक्ष्मतया उक्तमपि आसीत्। तर्हि अद्य अस्माकं सूत्रमस्ति अकः सवर्णे दीर्घः। दीर्घसन्धिविधायकं सूत्रमस्ति अकः सवर्णे दीर्घः इति। अस्तु, अत्र पश्यामः। पूर्वं पदच्छेदं कुर्मः, ततः परम् अस्यार्थं पश्यामः। पश्यन्तु, अत्र अकः अस्ति, सवर्णे अस्ति, दीर्घः अस्ति। पदत्रयं स्पष्टं दृश्यते अस्माभिः। अस्तु, अत्र इको यणचि। अस्तु, पूर्वम् अस्य विभक्तिं पश्यामः। अकः इति पञ्चम्याः एकवचनान्तं रूपम्। अस्तु, सवर्णे इति सप्तम्यन्तं रूपं, दीर्घः इति प्रथमान्तं च रूपम् अस्ति। अस्तु, एवं प्रकारेण पदत्रयम् अस्ति सूत्रे। इदानीम् इको यणचि इत्यतः यथा सर्वत्र सम्बन्धः जायमानः अस्ति, तथैव अत्रापि अचि इत्यस्य सम्बन्धः भवति। अचि इत्यस्य का विभक्तिः? आम्, सप्तमी विभक्तिः अस्ति। अस्तु, पुनः एतस्य अकासवर्णे दीर्घस्य इत्यस्य संख्या भवति षष्ठमाध्यायस्य प्रथमपादस्य 1+100तमं सूत्रमस्ति। अस्तु, अतः एकः पूर्वपरयोः इत्यस्य अधिकारः अस्ति वा अत्र? कुत्र यावत् गच्छति? एकः पूर्वपरयोः इत्यस्य अधिकारः कुत्र यावत् गच्छति? आम् सत्यं। तर्हि अत्रापि एकः पूर्वपरयोः इत्यस्य अधिकारः आयाति। अस्तु, तर्हि पूर्वपरयोः इति स्थानेन सह सम्बध्यते। पुनः एक आं वदन्तु। इत्युक्ते एतस्य सूत्रस्य या संख्या अस्ति खलु 6184। अस्तु, एतस्य संख्या बहुधा अस्माभिः लिखितम् अत्र। एषा अस्य सूत्रस्य संख्या अस्ति। इतः आरभ्य पुनः षष्ठमाध्यायस्य प्रथमपादस्य 10+100 सूत्रं यावत् एतद् गच्छति। अस्तु, एतद् अस्माभिः स्मर्यते प्रायः बहुभिः। तर्हि एकः पूर्वपरयोः इत्यस्य अधिकारः अत्रापि आगच्छति। एवं प्रकारेण अत्र अस्माकं पार्श्वे पदानि जातानि। अकः सवर्णे अचि पूर्वपरयोः एकः दीर्घः। दीर्घः इति प्रथमान्तं पदमस्ति। एतदेव आदेशबोधकं पदमस्ति। कस्यचित् दृश्यते खलु? दृश्यते खलु? अस्तु, तर्हि दीर्घः इति प्रथमान्तं पदम् आदेशबोधकं पदमस्ति। कीदृशं पदमस्ति? आदेशबोधकं पदमस्ति। अतएव इयं सन्धि दीर्घसन्धि इत्युच्यते, यतोहि दीर्घपदेन आदेशः विहितः वर्तते, अतः दीर्घसन्धि इत्युच्यते। अस्तु, पुनः पश्यामः। एषः आदेशः, अतः एकः इति विशेषणम् आदेशे अन्वेति सर्वत्र, अतः एकः दीर्घः आदेशः अथवा दीर्घः एकादेशः एवं वक्तुं शक्यते। अस्तु, तर्हि एतत् जातम् अस्माकम् आदेशखण्डः। पुनः स्थानिखण्डे किं किं पदमस्ति इति पश्यामः। अकः अस्ति, पुनः सवर्णे अस्ति, पुनः अचि अस्ति, पुनः पूर्वपरयोः स्थाने इति भविष्यति। पूर्वपरयोः इति कीदृशं पदमस्ति? का विभक्तिः अत्र? आम्,
षष्ठी द्विवचनम् अस्ति, अतः का परिभाषा आगच्छति अत्र षष्ठ्यन्तं पदं दृष्ट्वा? अस्तु, तर्हि पूर्वपरयोः इत्यस्य का अर्थः? आम्, तर्हि पूर्वपरयोः इत्यस्य पूर्वपरयोः स्थाने इत्यर्थः आयाति खलु? स्थाने। अस्तु, अत्र इदानीम् अकः सवर्णे अचि पूर्वपरयोः स्थाने एकः दीर्घः आदेशः इति अस्माकं सामान्यार्थः निष्पन्नः। इदानीं पश्यामः, अत्र अकः यत् लिखितं स अक प्रत्याहारस्य बोधकः अस्ति। अक इति प्रत्याहारस्य बोधकः। मार्जनी न दृश्यते। अक इति प्रत्याहारस्य बोधकः। अक प्रत्याहारे के वर्णाः आगच्छन्ति? आम्, पश्यामः, अक प्रत्याहारे वर्णाः आगच्छन्ति अ, इ, उ, रि, ऋ। पर्याप्तम्। एते वर्णाः अक प्रत्याहारे आगच्छन्ति। पुनः अच प्रत्याहारे के वर्णाः आगच्छन्ति? वदन्तु शीघ्रम्। अच प्रत्याहारे के रील्, री, ए, ओ, ऐ, औ। इदानीम् अकः अक प्रत्याहारस्थ वर्णात् इति अस्माभिः विश्लेष्य अस्य अर्थः वक्तुं शक्यते। अक प्रत्याहारात् अथवा अक प्रत्याहारस्थ वर्णात् इत्युक्ते अक प्रत्याहारे ये वर्णाः सन्ति तस्मात् परे। तस्मात् किं परे भवति? सवर्णे अचि परे। सवर्णे अचि इति सप्तम्यन्तम् अस्ति, अतः सवर्णे अचि परे। अस्तु, तर्हि अक प्रत्याहारानन्तरं सवर्णः अच यदा भवति, अच प्रत्याहारस्थ वर्णाः भवन्ति, किन्तु अच प्रत्याहारे तु एते सर्वेपि वर्णाः आगच्छन्ति। अस्तु, किन्तु अस्माभिः किम् अपेक्षितम्? अत्र यः अक भविष्यति, अस्मिन् खण्डे पूर्वं यः अक भविष्यति तस्य सवर्णः एव अच यदा अत्र भवति, तर्हि द्वयोः स्थाने, पूर्वपरयोः स्थाने दीर्घ एकादेशः भवति इति परिस्थितिः अस्माकम् आयाति। सूत्रस्य स्थितिः आयाति एषा। पुनः अत्र पश्यामः, सावर्ण्यं च सवर्णसंज्ञाविधायकं सूत्रं किम् अस्ति? आम्, तुल्यास्य प्रयत्नं सवर्णं। सत्यं। तर्हि अकः सवर्ण अच द्रष्टव्यं चेत् तस्य आस्यं पुनः प्रयत्नश्च अस्माभिः द्रष्टव्यः। आस्यं नाम किम्? तुल्यास्य आस्यं मुखं, किन्तु अत्र आस्यपदे आम् उच्चारणस्थानं। तुल्यास्य प्रयत्नम् इत्यत्र आस्यपदेन उच्चारणस्थानानां ग्रहणम्। अतः अकः उच्चारणस्थानं मेलनीयं, पुनः प्रयत्नः मेलनीयः। अस्तु, यस्य येन तुल्यं भविष्यति तयोः एव परस्परं सवर्णसंज्ञा भवति। अतः पश्यामः, एतत् प्रयत्नेन तत्र आभ्यन्तरप्रयत्नः गृह्यते। अचां कः आभ्यन्तरप्रयत्नः कः भवति? विवृतं स्वराणाम्। अस्तु, तर्हि एतेषां सर्वेषामपि प्रयत्नः तु विवृतः। अतः प्रयत्नेन अस्माकं कार्यं न चलितं। पुनः आस्यं पश्यामः। अस्तु, उच्चारणस्थानं। तर्हि अकारस्य उच्चारणस्थानं किम्? कण्ठः। अत्र अहं लघुतया लिखामि, अवगच्छन्तु। इकारस्य उच्चारणस्थानं किम्? तालु। अस्तु, उकारस्य? अस्तु, ऋकारस्य? मूर्धा। पुनः ऋकारस्य?
दन्तः। अस्तु, तर्हि अत्रापि पुनः एकारस्य उच्चारणस्थानं किम्? कंठतालु। अतः प्रयत्नः तु समानः, किन्तु अयं न मिलितः क्वापि। कंठतालु कस्यापि नास्ति। ओकारस्य कंठोष्ठम्, अतः कंठोष्ठम् अपि कस्यापि अकः उच्चारणस्थानं नास्ति, अतः सवर्णसंज्ञा न भवितुम् अर्हति केन सह। पुनः ऐकारस्यापि तथा औकारस्यापि तथा, अतः एते अपसारिताः, स्पष्टतया अपसारिताः। अस्तु, पुनः अस्माभिः सवर्णसंज्ञा द्रष्टव्या। अकः सवर्णे अचि परे, अतः अकारस्य सवर्ण अच् कः भविष्यति? एतेषु सवर्ण अकारः एव भविष्यति, यतोहि प्रयत्नः तु सर्वेषां समानः, किन्तु उच्चारणस्थानं भिन्नं भिन्नम् अस्ति। अत्रापि अकारस्य स एव उच्चारणस्थानः, अतः तदेव उच्चारणस्थानम्। अतः अकारस्य अकारेण सह सवर्णसंज्ञा, इकारस्य इकारेण सह, उकारस्य उकारेण सह। अस्तु, तथैव ऋकारस्य ऋकारेण सह सवर्णसंज्ञा, ऋकारस्य च ऋकारेण सह सवर्णसंज्ञा। अतः एतदेव सामान्यतया किमुच्यते? अकारानन्तरम् अकारः अस्ति चेत् दीर्घः, एतदर्थमेव उच्यते, यतोहि सवर्णसंज्ञा तेनैव सह भवति। तर्हि दीर्घः भवति। अकारस्य दीर्घः कः? आकारः। आकारः। तर्हि आकारः आदेशः भवति। पुनः अत्र अकः इत्यत्र आकारः अपि भवति चेत् कः आदेशः? किमर्थम्? आम्, अकसवर्णे दीर्घः तु अस्ति एव, किन्तु आकारः तु अच् प्रत्याहारे नास्ति, पुनः अक् प्रत्याहारे नास्ति खलु। कथमस्य ग्रहणम्? आम्, सत्यम्, अणुदित्सवर्णस्य च प्रत्ययः। यतोहि अत्र अक अपि अविधीयमानः अस्ति, पुनः अच् अपि अविधीयमानः अस्ति, अतः अत्र 18 अपि भेदाः अस्य ग्रहीतुं शक्याः। किन्तु यत्रापि सवर्ण अच् परे भविष्यति अक प्रत्याहारानन्तरं, तत्र दीर्घः एव आदेशः, यतोहि दीर्घः विधीयमानः, अतः अस्य परिवर्तनं न भवति इति अस्माभिः प्रायः कदाचित् चर्चितमपि आसीत्। अस्तु, एतत् स्पष्टं खलु? तथैव सर्वेषामपि वर्णानाम् अवगन्तव्यम्। अत्र कति परिस्थितयः आगच्छन्ति इति पश्यामः। एवं प्रकारेण अकः सवर्णे दीर्घः किमिति प्रश्नः अस्ति वा? किमिति किञ्चित् उच्चैः वदन्तु। प्रयत्न, आभ्यन्तर प्रयत्नः अस्ति। भवान् प्रथमकक्षायां नासीत् खलु, संज्ञाप्रकरणं नाधीतवान् खलु अत्र, अतः तत् अपरिचितः शब्दः सः प्रतिभाति, किन्तु ये पठितवन्तः तेषां परिचितो सः। अस्तु, विवृतः प्रयत्नः अस्ति, आभ्यन्तर प्रयत्नः अस्ति। कति आभ्यन्तर प्रयत्नाः सन्ति? कश्चन वदतु। आभ्यन्तर, के आभ्यन्तर प्रयत्नानां नामानि वदन्तु। कश्चन एकः वदेत्। शेखर जी, भवान् वदतु। आभ्यन्तर अस्तु, तर्हि एतत् अत्र विवृतप्रयत्नः अन्तर्भूतः भवति खलु। आम्, स्वराणाम् अस्ति, तेषां नाम। अस्तु, इदानीम् अवगतवन्तः विवृत किमर्थं लिखितम्? विनोद जी, अस्य अर्थः अस्य अर्थः अपेक्षितः वा? तदानीं मया अर्थः अपि उक्तः आसीत्। विवृतम् इत्युक्ते विकसनं, मुखस्य विकसनं भवति। यत् यत् उच्चारणस्थानम् अपेक्षितं ततः तस्य सम्यक् निर्गतिः भवति, वायुप्रवाहः च भवति इति मया विस्तृततया तदानीं ज्ञापितम् आसीत्। कश्चन वक्तुम् अर्हति वा विवृत इत्यस्य अर्थः कः?
भवति खलु विकासः इत्युक्ते विकासः भवति उच्चारणस्थानानां। तथा सम्यक् वायुः यदा प्रवहति तदा उच्चारणकाले यदा सम्यक् वायुप्रवाहः भवति तदा तस्य कस्यचित् वर्णस्य उच्चारणस्थानं विवृत इत्युच्यते। प्रयत्नः अस्तु, आभ्यन्तरप्रयत्नः विवृत इत्युच्यते। एतस्य विशदविवेचनं कृतम् आसीत्। भवता एतत् द्रष्टव्यं चेत् अस्तु, वीडियो लिंक मया दास्यते, चिन्ता नास्ति, भवन्तः तत्र पश्यन्तु। अत्र अग्रे चलामः। इदानीम् अस्माकं पार्श्वे एते परिस्थितयः आगच्छन्ति, पञ्चपरिस्थितयः आगच्छन्ति। अत्र कदापि संशयः न धरणीयः। एवं सामान्यतया अकारानन्तरम् अकारः चेत् दीर्घः एव इति अस्माभिः सामान्यतया उच्यते, किन्तु अनेन सूत्रबलेनैव उच्यते। पश्यन्तु, इकारस्य दीर्घः कः? वदन्तु शीघ्रम्। ईकारः। अस्तु, उकारस्य ऊकारः। पुनः ऋकारस्य ऋकारः। अस्तु, ऋकारस्य ऋकारस्य दीर्घः भवति, तर्हि न भविष्यति। अस्तु, एचामपि द्वादश तेषां ह्रस्वाभावात् ऋकारस्य द्वादश तस्य ह्रस्वाभावात् नहीं इत्युक्ते एचामपि द्वादश तेषां ह्रस्वाभावात् अस्य दीर्घः न भवति। अस्तु, अतः दीर्घः ऋकारः न भविष्यति। एतद् अवधेयम् अत्र। यद्यपि प्राप्तं किन्तु तत् सवर्णः नास्ति एव, अतः स न भवति। पुनः अस्य उदाहरणं पश्यामः। एतत् स्पष्टं खलु? अत्रैव यथा आकारानन्तरम् आकारः चेत् आकारः, अकारानन्तरम् आकारः चेदपि आकारः। एकमहं लिखित्वा दर्शयामि, पुनः भवन्तः स्वयमपि ज्ञातुं शक्नुवन्ति। एतद् भवति, पुनः एतद् भवति, पुनः एतद् भवति। अस्तु, पुनः अयं भवतु, अथवा प्लुत अकारः भवतु। यथा अस्माभिः उपदेशे जनुनासिक इत्यत्र नहीं एतत् ऊकालो ह्रस्व दीर्घ प्लुतः इत्यत्र सन्धिकाले अस्माभिः दृष्टमासीत् खलु। एतत् ऊकालो ह्रस्व दीर्घ प्लुतः इत्यस्य सन्धिवेलायां दृष्टमासीत् खलु। स्मर्यते? आम्, कुत्र दीर्घः जातः आसीत्? पश्यन्तु, उकालः आसीत्, तर्हि उवर्णानन्तरम् उवर्णः चेत् उ आसीत्। अस्तु, दीर्घः जातः आसीत्। पुनः दीर्घानन्तरं प्लुतः अस्ति चेदपि दीर्घ एव आदेशः आसीत् तत्र। एवम् अस्माभिः वारद्वयं सन्धिकृतः आसीत् खलु। अतः एवं किमपि भवति, किमिति रे का दीर्घ नहीं होता, अनभिधान है। हाँ, रे उसका दीर्घ बनाना ही नहीं है, प्रयोग भी नहीं होता। भविष्यति चेत ऋकारः भविष्यति। अस्तु, अस्य किं करिष्यते? पश्यन्तु, एतत् रील् रे अस्ति चेत् अस्य दीर्घः कः भवितुम् अर्हति? दीर्घ ऋकारः भवितुम् अर्हति, यतोहि रील् रि वर्णयोर्मिथः सावर्ण्यं वाच्यम्। रि वर्णस्य दीर्घः नास्ति चेत् अयं रि दीर्घं स्वीकरिष्यति, यतोहि द्वयोः सावर्ण्यम् अस्ति। अतः पुनः अत्र रील् रि अस्ति चेदपि रि भविष्यति। एषः अंशः मया त्यक्तः आसीत्, तर्हि अपि दीर्घ ऋकारः भविष्यति, यतोहि रील् रि वर्णयोः सावर्ण्यम् उक्तम् अस्ति। यद्यपि यतोहि उच्चारणस्थानं प्रयत्नश्च तुल्यं नास्ति, तथापि द्वयोः सवर्णसंज्ञा उक्ता। अतः रील् रि इत्यनयोः अपि यदा सन्धि भविष्यति तर्हि दीर्घ आदेशः भविष्यति। अस्तु, एषः अंशः मया त्यक्तः आसीत्।
किमिति किमिति भवतः प्रश्न? आपने कहा अगर लहरी में आया हो जाए तो क्या वहाँ पर कौन सा शब्द होगा? सवर्ण दीर्घ नहीं होगा वहाँ। री के साथ आ जाए तो कहाँ सवर्ण दीर्घ होगा? किसने कहा? अ के बाद री दोनों की सवर्ण संज्ञा है क्या? तो दीर्घ क्यों होगा वहाँ? आम सवर्ण अवगन्तव्यः। अतः किमस्ति, भवतः अतिरिक्ततया सम्पर्कं कर्तुम् अर्हन्ति, अहं ज्ञापयिष्यामि, किन्तु इदानीम् अग्रे चलामः। अस्तु, तर्हि एवं परिस्थितयः अत्र भवितुम् अर्हन्ति। अत्र किमपि वा भवतु, किन्तु आदेशः दीर्घः एव भविष्यति। अस्तु, अत्र अन्येपि परिस्थितयः भवितुम् अर्हन्ति, भवन्तः निर्मीय द्रष्टुम् अर्हन्ति। इत्युक्ते ह्रस्व अनन्तरं ह्रस्व दीर्घ अनन्तरं दीर्घ पुनः प्लुत अनन्तरं प्लुत, पुनः एतेषां विक्रमः, किन्तु आदेशः दीर्घः एव भविष्यति। अस्तु, एष एव अर्थः अस्ति अकारसवर्णे दीर्घः इत्यस्य। इत्युक्ते अक प्रत्याहारस्थ वर्णानन्तरं सवर्ण अच प्रत्याहारस्थ वर्णः यदा भवति तदा द्वयोः स्थाने, इत्युक्ते पूर्वपरयोः स्थाने एकः दीर्घः आदेशः भवति। इदानीम् अस्य उदाहरणं पश्यामः। अस्य उदाहरणं पश्यामः। एतदुदाहरणम् अस्ति, दैत्यादिः अस्ति। एकं प्रथमम् उदाहरणम् अत्र दैत्यादिः दत्तम्। दैत्य पुनः अरिः। अत्र पश्यन्तु, अन्तिमः अकारः अस्ति वा? अकारः अस्ति खलु? अत्रापि पुनः अकारः अस्ति। अतः द्वयोः स्थाने कः आदेशः भविष्यति? दीर्घः आकारः। अस्तु, केन सूत्रेण? केन सूत्रेण? अकसवर्णे दीर्घः इत्यनेन। अस्तु, तर्हि एते वर्णाः आगताः। मेलयामः चेत् किं रूपं भविष्यति? दैत्यादिः। दैत्यादिः। अस्तु, एतत् अवर्णानन्तरम् अवर्णस्य उदाहरणम् एकं दत्तम् आचार्येण। पुनः अपरम् उदाहरणं पश्यामः। शिरीषः किमिति? गुण इत्युक्ते गुण कदा प्राप्नोति? अवर्णानन्तरम् अच् प्रत्याहारस्थ वर्णः। मया उक्तम् आसीत् तदानीं प्राप्नोति, किन्तु गुणापवादः भवति अयमपि। अस्मिन् एतत् गुण कदा प्राप्नोति? अवर्णानन्तरम् आद्गुणः भवति खलु? अवर्णात् अचि परे भवति। तर्हि अ इ उ रि ऋ अस्मिन् अंशे वदामि इदानीम् ए ओ ऐ इदानीम् औ। अस्तु, एतत् सर्वं भवति चेत् गुणः प्राप्नोति खलु? किन्तु अवर्णानन्तरम् एच् पदे अस्ति चेत् किम् उक्तमासीत् अस्माभिः? वृद्धिः प्राप्नोति। अस्तु, तर्हि सामान्येन गुणः प्राप्नोति। आम्, निष्कासयति। अस्तु, अत्र सत्यं। तर्हि अत्र गुणः प्राप्नोति स्पष्टतया, किन्तु गुणस्य अपवादः भवति अस्मिन् खण्डे वृद्धिः। एच प्रत्याहारः परे चेत् वृद्धिः एव करणीया, यतो यत्रापि गुणः क्रियते चेत् वृद्धेः कृते स्थानं न लभ्यते। तथैव अवर्णानन्तरम् अवर्णः अस्ति चेत् दीर्घः भविष्यति, यतोहि यदि अत्रापि गुणः चेत् दीर्घस्य कृते स्थानं न लभ्यते। प्राप्तं भवति, किन्तु इत्युक्ते सामान्यतया उत्सर्गतः प्राप्नोति, किन्तु यदा अकसवर्णे दीर्घ, यावत् पर्यन्तम् अस्माकम् अकसवर्णे दीर्घ इत्यस्य संज्ञानं नास्ति
तावत् पर्यन्तम् एव प्राप्नोति, किन्तु तद् ज्ञानं प्रामाणिकं नास्ति खलु। यतोहि अकः सवर्णे दीर्घः इति सूत्रं तु शास्त्रे उल्लिखितमस्ति। अतः एतस्य संज्ञानं यदा भवति तदा अस्माकं भ्रमः अपगच्छति। यत् अवर्णानन्तरम् अवर्णः अस्ति चेत् गुणः, अत्र गुणः न इति ज्ञानम् अस्माकं जायते। अद्य जातं खलु, गुणः अत्र नास्ति, अपि तु किमस्ति, अत्र दीर्घः अस्ति। एतत् सम्यक् ज्ञानम् अस्ति, प्रामाणिकं ज्ञानम् अस्ति। अप्रामाणिकेन ज्ञानेन कार्यं न चलति खलु। अतः प्रामाणिकं ज्ञानं कारयति अकाशवर्णे दीर्घः इति शास्त्रम्। यत् अवर्णानन्तरम् अवर्णः अस्ति चेत् दीर्घः एव करणीयः, गुणः न करणीयः कदापि। अस्तु, आम्, आवश्यकता अस्ति न वा? आवश्यकता तु नास्ति एव, यतोहि दैत्यारिः इति प्रयोगः इत्युक्ते यदि व्याख्यानं कुर्मः खलु, भवान् सम्यक् व्याख्यातुम् इच्छति तत् प्रयोगं चेत् तत्र आद्गुण इत्यस्य उल्लेखं कुर्वन्तु। यत् आद्गुणः इति शास्त्रम् एवं वदति, अतः अत्र गुणः प्राप्तः, किन्तु तस्य अपवादभूतम् अकाशवर्णे दीर्घः इति सूत्रम् आगच्छति। पुनः तत् वदति यत् अवर्णानन्तरं यदा अवर्णः अस्ति चेत् दीर्घः एव करणीयः। अतः तदेव ज्ञानं प्रामाणिकम् अस्माकम्। अतः अत्र दीर्घः एव भविष्यति इत्येवं व्याख्यातुं शक्नोति, किन्तु अस्य तस्य प्रसङ्गः, तस्य प्राप्तिः न भवति अत्र। इत्युक्ते प्रसक्तिः न भवति, प्राप्तिः भवति, प्रसक्तिः न भवति इति वक्तुं शक्यते। प्रसक्तिः इत्युक्ते तस्य प्रसङ्गः, तस्य कार्यम्। अतः दैत्यारिः इति प्रयोगः अवगतः खलु। द्वितीयम् उदाहरणम् अस्माकम् अस्ति श्रीशः। श्री पुनः ईशः। पश्यन्तु, अत्र कः वर्णः अस्ति अन्ते? अस्य आम्, क पुनः र पुनः इ भवति श्री। अस्तु, पुनः ईकारः। ईकारानन्तरम् ईकारः अस्ति खलु अत्र, अतः कः आदेशः भविष्यति? दीर्घ आदेशः भविष्यति। दीर्घः कः? ईकारः एव। अतः श्रीशः मेलयामः चेत् श्रीशः इति रूपम् आयाति। अस्तु, अत्रापि दीर्घः जातः। अस्तु, स्पष्टं खलु। एतद् इकारस्य एकम् उदाहरणं दर्शितम्। अत्र ईकारानन्तरम् ईकारस्य एतदर्थं दर्शितं, यतोहि अस्माभिः अनुदित सवर्णस्य च प्रत्यय इत्यस्य स्मरणं भवतु अस्माकम्। अस्तु, पुनः विष्णुदयः। विष्णुदयः किम् उदाहरणमस्ति? विष्णुदयः, विष्णु पुनः उदयः। अस्तु, अत्र उकारानन्तरम् उकारः अस्ति खलु, तर्हि कः आदेशः? दीर्घ उकारः। केन सूत्रेण? अकाशवर्णे दीर्घः इत्यनेन। अस्तु, मेलयामः चेत् विष्णुदयः। विष्णुदयः। अस्तु, स्पष्टमस्ति। उकारस्य उदाहरणम् इदं। पुनः होत्रीकारः इति दत्तम्। होत्रीकारः। होत्रीकारः इत्यस्य होत्री पुनः ऋकारः। अत्र पश्यन्तु, अत्र कस्य सूत्रस्य प्राप्तिः अस्ति? यत् वयं पठितवन्तः इदानीं यावत्, तेषु कस्यापि प्राप्तिः अस्ति वा अत्र? आम्, यतोहि एक प्रत्याहारस्थवर्णः अस्ति अत्र, पुनः अत्र अच् प्रत्याहारस्थवर्णः अस्ति, अतः एकः स्थाने यणः प्राप्तिः अस्ति। किन्तु आम्,
विष्णुवदय तत्रापि युगपदस्य आम तत्रापि प्राप्नोति, आम तत्रापि प्राप्नोति, किन्तु तत्सर्वं बाधित्वा अकास यदा सवर्ण अच् पदे अस्ति चेत् अकासवर्णे दीर्घ इत्यस्य प्रसक्तिः भवति। अस्तु, तथैव तत्रापि प्राप्तिः अस्ति इत्युक्ते वयं दीर्घ इकारं दृष्टवन्तः खलु, तत्रापि प्राप्यते। आम्, अस्य समाधानं भवितुं शक्यते किमिति? यथा विप्रतिषेधे परस्परे। हाँ, तदपि एतत् तस्य संख्या द्रष्टव्या, परसूत्रं यदस्ति तत् करणीयं सामान्यतया। एको यनिचितः परम् अकासवर्णदीर्घः वर्तते। आम्, तेनापि अस्य सूत्रस्य प्रवृत्तिः भविष्यति। आम्, तेनापि प्रवृत्तिः भवितुमर्हति। पुनश्च एतत् किमस्ति, अपवादत्वेनापि वयं वक्तुम् अर्हामः, यतोहि तस्मिन् अंशे प्राप्नोति। तस्मिन् अंशे इत्युक्ते गुणः सर्वत्र प्राप्यते, अन्यत्र सर्वत्र, किन्तु अकारांशे केवलम् अस्य प्राप्तिः अस्ति, अतः अपवादमपि वक्तुं शक्नुमः। विप्रतिषेधत्वेनापि वक्तुं शक्यते। अस्तु, तर्हि होत्री ऋकारः, अत्र ऋकारः अस्ति, पुनः ऋकारः अस्ति। यद्यपि सर्वत्र यत् इक् प्रत्याहारस्य यत्र विषयः अत्र आगच्छति तत्र इको यणचि इत्यस्य प्रसङ्गः भवति, किन्तु सवर्ण अच् यदा कदापि भवति तदा कः आदेशः भविष्यति? दीर्घ एव आदेशः भविष्यति। अतः अस्य स्थाने दीर्घ आदेशः चेत् कः दीर्घः? ऋकारः। केन सूत्रेण? अकासवर्णे दीर्घः। पुनः अस्य एकम् इतोपि विच्छेदं कर्तुं शक्नुमः वयं, होत्रीकारः। एतत् जातं खलु, होत्रीकारः मेलयामः चेत् ऋकारस्य ऋकारः जातं। पुनः अत्र यदि ऋकारः भवति, होत्री ऋकारः यदि कुर्मः चेदपि कः दीर्घः भविष्यति? ऋकारः एव भविष्यति। अतः एतत् स्वरूपे भेदः न भविष्यति, किन्तु विग्रहकरणे अर्थक्रमे च भेदः भविष्यति। अत्र होत्री ऋकारः अपि होत्रीकारः, होत्री ऋकारः अपि होत्रीकारः, अतः एव एकमेव उदाहरणं दत्तम्। अस्तु, तत्रैव ऋकारस्य ऋकारस्य च अवगमः भवतु। एवं प्रकारेण किमिति? लकारः आगमिष्यति वा? लकारः होत्लकारः कथं? यतोहि सवर्णसंज्ञा जाता खलु, ऋकारस्य स्थाने ल कदा भवति? अत्र भवतु ऋकारः। इका स्थाने यण् कदा भवति? अचि परे भवति खलु, अत्र तु ऋकारः परे अस्ति, अतः ऋकारस्य स्थाने लकारः कथम्? होत्री ऋकारः अपि अस्ति। अस्तु अस्तु अस्तु, तर्हि होत्री ऋकारः अपि भविष्यति और होत्रीकारः अपि भविष्यति इति रूपद्वयं सिद्धान्तकौमुद्याम् अस्ति। एतत् प्रायः एतत् लघु सिद्धान्तकौमुद्याः विषयः नासीत्, अतः मया न चर्चितः अत्र। अस्तु, इदानीं यावत् मया तु न दृष्टमेव। अत्र एतदस्ति ऋवर्णयोर्मिथा सावर्ण्यं वाच्यम्, एतदेव वार्तिकम् अस्ति। यदि वयं सिद्धान्तस्य विषयम् अत्र चर्चयामः चेत् एषः ग्रन्थः अस्माकं कदापि पूर्णतां नयिष्यति। अस्तु, एतत् सम्यक् भणितं भवता, एतत् संज्ञानं भवतु अस्माकम्। आम्, होत्री ऋकारः अपि भविष्यति, होत्री ऋकारः अपि भविष्यति। उभयविधम् अपि विग्रहं वयं कर्तुं शक्नुमः अत्र, यतोहि ऋवर्णयोः सवर्णसंज्ञा भवति खलु, अतः द्वयोः स्थाने एकः एव दीर्घः, ऋकारः एव दीर्घः। अस्तु, अप्रसिद्धः तु भविष्यत्येव, किन्तु यदि अस्ति चेत् किं करिष्यन्ति?
अत्र ऋकारानन्तरं ऋकारस्य दीर्घः उक्तः खलु, अप्रसिद्धः तु अस्ति किन्तु संज्ञानं तु भवतु। यदि प्रसिद्धताम् एष्यति भवत्पुरस्तात् तदा किं करिष्यते? तदर्थम् अस्माभिः ज्ञेयम् एतत्, चिन्ता नास्ति। अस्तु, अग्रे चलामः। आम्, नहीं, पश्यन्तु, उच्चारणस्थानं भिन्नं आम्, तथापि सावर्ण्यम् उक्तम् अस्ति खलु, रील् ऋवर्णयोर्मितः सावर्ण्यं वाच्यम् इति अतिरिक्तं वचनं कृतं खलु। सवर्णसंज्ञा न प्राप्ता, अतः एव वचनस्य आवश्यकता। यदि प्राप्ता चेत् वचनं किमर्थम्? अस्तु, कश्चन अन्यः प्रश्नः अस्ति वा? इत्युक्ते होता भवति यज्ञकर्मणि कश्चन ऋषिविशेषः भवति। अस्तु, होता तस्मै उच्यते। सः यदा ऋकारम् उच्चारयति तदा होत्री ऋकारः उच्यते। होतुः ऋकारः, होत्रा उच्चरितः ऋकारः अथवा होत्रा उच्चरितः ऋकारः इति तस्य अर्थः वयं वक्तुं शक्नुमः। अस्तु, अग्रे चलामः। तर्हि दीर्घसन्धिविधायकम् एकमेव सूत्रम् अत्र आगच्छति, पुनः पररूपप्रकरणम् आरभते। अस्तु, दीर्घसन्धिविधायकम् एकमेव इदम्। आम्, आम्, पूर्वरूपम् आरभते। अस्तु, तर्हि अस्माकं सूत्रमस्ति एङ्गः पदान्तादति। एङ्गः पदान्तादति किं सूत्रमस्ति? एङ्गः पदान्तादति। अस्तु, अत्र पूर्वरूपस्य प्रकरणं कथम् आयाति? पूर्वपरयोः। अत्र पश्यामः किं किं पदमस्ति, पश्यामः पूर्वम्। एङ्गः अस्ति, पदान्तात् अस्ति, पुनः अति अस्ति। अस्तु, अति वर्तते। अत्र अति इति सप्तम्यन्तं पदं वर्तते, पदान्तात् इति पञ्चम्यन्तं पदं भवति, पुनः एङ्गः इत्यपि पञ्चम्यन्तं पदं भवति। अतः पञ्चम्यन्तपदयोः परस्परं विशेष्य विशेषणभावः भवति। अस्तु, पुनः अत्र अमिपूर्वः एकं सूत्रमस्ति। किं सूत्रमस्ति? अमिपूर्वः। अमिपूर्वः इत्यतः पूर्वः इत्यस्य अनुवृत्तिः आगच्छति। अमिपूर्वः एङ्गः पदान्तादति इत्यस्य संख्या अस्ति 109। अस्तु, पुनः अमिपूर्वः इत्यस्य संख्या भवति 107 प्रायः। सत्यं। तर्हि इतः किञ्चिदिव पूर्वम् अस्ति, अतः अमिपूर्वः इत्यतः पूर्व इत्यस्य अनुवृत्तिः अत्र आगच्छति। अस्तु, एतद् एव पूर्वपदं यदस्ति तत् पूर्वरूपबोधकं भवति अत्र। अस्तु, पुनः एङ्गः पदान्तात् एङ्गः, पदान्त अस्ति एव अत्र, पदान्तात् एङ्गः अतिपरे, अति इति सप्तम्यन्तम् अस्ति, अतः अतिपरे, पदान्तात् एङ्गः अतिपरे पूर्वपरयोः। अत्रापि एकः पूर्वपरयोः इत्यस्य सम्बन्धः भवति। अस्तु, तर्हि अत्र एकः इत्यस्य सम्बन्धः प्रायः नहि, पूर्वपरयोः स्थाने पूर्वरूपं यदि वदामः चेदेव एकः एव पूर्वरूपम् एकः एव भवति, पूर्वस्य रूपं। तर्हि पूर्वपरयोः इत्यस्य सम्बन्धः भवति, पुनः पूर्वः इति अस्ति, पूर्वरूपं बोधयति। अयमेव च अस्माकं भवति आदेशः। अत्र किं भवति? आदेशः। एकः यदि सम्बद्धुम् इच्छामः चेत् पूर्वरूपम् एकादेशः एवमपि कर्तुं शक्यते। अस्तु, तर्हि अस्माकम् अर्थः आगतः, पदान्तात्
एङः अतिपरे पूर्वपरयोः स्थाने, पूर्वपरयोः इति षष्ठ्यन्तं पदम्, अतः पूर्वपरयोः स्थाने पूर्वरूपम् एकः आदेशः। अस्तु, इति अस्माकं सूत्रार्थः आगच्छति। इत्युक्ते यदा पदान्त एङ् भविष्यति तदनन्तरम् अत्परे अस्ति, इत्युक्ते अवर्णः, ह्रस्व अवर्णः परे अस्ति। अत्र प्रायः अति इत्यत्र तपरकरणं वर्तते। पुनः तपरकरणं यदा भवति चेत् किं सूत्रम् आगच्छति? तर्हि ह्रस्ववर्णः एव अपेक्षितः। अस्तु, पदान्तात् एङः अतिपरे द्वयोः स्थाने कः आदेशः भवति? पूर्वरूपम् एकः आदेशः भवति। अस्तु, तर्हि अस्माकं सूत्रस्य का परिस्थितिः उत्पद्यते इति पश्यामः। अत्र एङ् भवतु, एङ् प्रत्याहारस्थ वर्णः भवतु अत्र, किन्तु तदपि एङ् कीदृशः सः पदान्त भवतु। पदान्त एङ् यदा भवति पुनः अत् परे यदा भवति, अत् इत्युक्ते अवर्णः वक्तुं शक्यते, तर्हि द्वयोः स्थाने किं भविष्यति? किं भविष्यति? पूर्वरूपं भविष्यति। अस्तु, पूर्वरूपम् एकादेशः भवति। इयमेव परिस्थितिः सूत्रस्यास्य आगच्छति। तर्हि अत्र अर्थं पश्यामः अस्य। अत्रापि एतदेव लिखितं, पदान्तात् एङः अतिपरे पूर्वरूपम् एकादेशः स्यात् इति। अस्तु, स्पष्टमेव अस्ति। अस्य उदाहरणं पश्यामः। एतत् त्यजामः एवमेव। हरिव इति अस्ति। हरे अस्ति, हे हरे इति संबोधनस्य रूपमस्ति। हरे, अतः पदमस्ति खलु, हरे इति पदमस्ति, अस्ति खलु। अत्र अन्ते किम्? अन्ते एकारः। अस्तु, अतः पदान्त एङ् वर्तते। एङ् प्रत्याहारे के वर्णाः आगच्छन्ति? ए ओ। अस्तु, ऐ औ नहीं आयास्यति, एङ् प्रत्याहारे केवलम् ए ओ। अस्तु, अतः पदान्त एङ् अस्ति अत्र। पुनः अत्र अव इति अस्ति। अव इत्यत्र अत् परे अस्ति खलु, अत् परे अस्ति। अत् इत्युक्ते अकारः परे अस्ति, अतः द्वयोः स्थाने किं भविष्यति? पूर्वरूपं भविष्यति, एकारः भविष्यति। केन सूत्रेण? एङः पदान्तादति इति सूत्रेण पदान्त एङात् अतिपरे पूर्वरूपम् एकादेशः भवति। अतः हरे अव इत्यत्र एकारः जातम्। पुनः अत्र किं किम् अवशिष्टं पश्यामः। हर ए व। एतत् वयम् एवमपि लेखितुं शक्नुमः, हरेव। एतदपि लिखामः चेत् अशुद्धं नास्ति, शुद्धम् अस्ति। पुनः अत्र एकः इतोपि प्रकारः अस्ति लेखनस्य। हरे, पुनः एतत् चिह्नं युज्यते, पश्यन्तु, एतत् चिह्नं युज्यते मध्ये अव। अस्तु, एतदुच्यते खण्डाकारः अवग्रहो वा। अस्तु, एतत् चिह्नं किम् उच्यते? अवग्रह इत्युच्यते सामान्येन। अस्तु, एतत् कदा आगच्छति इत्युक्ते अयम् अकारः आसीत्, एतस्य रिप्रेजेंटेशन् कर्तुम् आगच्छति केवलम्। अत्र पूर्वरूपं जातम् अस्ति इति वक्तुं केवलं वयं चिह्नम् अत्र योजयामः। अस्य उच्चारणं न क्रियत एव। उच्चारणम् एतदेव भविष्यति सर्वदा, किन्तु केवलं दर्शयितुं यत् अत्र पूर्वरूपम् अस्ति, अकारस्य च पूर्वरूपम् अस्ति, अतः खण्डाकारः युज्यते। स्पष्टं खलु? स्पष्टमस्ति? अग्रे चलामः। पश्यन्तु, अग्रिमम् उदाहरणम् अस्ति। विष्णु
विष्णु एतदपि सम्बोधनस्यैव रूपमस्ति पुनः अव तद्वदेव पुनः अत्र पदमस्ति खलु पदमस्ति अत्र अन्ते किं वर्तते ओकार अयम् ओकार पदान्त एङ् अस्ति वा अस्ति खलु अत्र अत् परे अस्ति अतः द्वयोः स्थाने किं भविष्यति पूर्वरूपं भविष्यति ओकारः पूर्वरूपम् ओकारः केन सूत्रेण एव पदान्तादति इति सूत्रेण अत्र ओकारः भविष्यति अतः किं रूपम् अत्र आयास्यति विष्णो विष्णोव वक्तुं शक्यते विष्णोव इत्येव उच्चारणं भविष्यति किन्तु लेखने अस्माभिः एतत् प्रयोक्तुं शक्यते विष्णो पुनः अवग्रहः कुत्र योजयिष्यते ओकारानन्तरं यतोहि अनन्तरम् आसीत् खलु अकारः अतः अनन्तरम् एतद् योज्यते पुनः व विष्णोव इत्येव पठनीयम् अस्यापि उच्चारणं विष्णोव विष्णु अव उच्चारणं न भविष्यति यतोहि अस्य उच्चारणं न भवत्येव अवग्रहस्य खण्डाकारस्य वा उच्चारणं न भवति अस्तु कश्चन प्रश्नः अस्ति स्पष्टं खलु आं वदन्तु एचो अयवायावः कह सकते हैं यतोहि अत्र एच प्रत्याहारस्थ वर्ण अस्ति पुनः अत्र अच परे अस्ति अतः एचः क्रमात् अय अव आय भवति तर्हि एकारस्य स्थाने अय आदेशः ततः प्राप्नोति अत्रापि वयं विप्रतिषेधमपि द्रष्टुं शक्नुमः अपवादत्वम् अपि वक्तुं शक्नुमः अस्तु अस्तु अग्रे चलामः किमिति किमस्ति किम् उदाहरणमस्ति रामोऽस्मि रामः अस्मि ओकारः यदा भवति विसर्गस्य पश्यन्तु किमिति तत् अनन्तरं प्रसङ्गवशात् चर्चयिष्यामः तर्हि नो चेत् कन्फ्यूजन् भविष्यति अस्तु इदानीं पदान्त एङ् यत्र वर्तते तत्र सामान्येन अवगच्छामः यतोहि इदानीं यावत् अस्माकं सामान्यावगतिः जायमाना अस्ति पुनः अपवादं वयं कस्य कस्य दृष्टवन्तः आद्गुण इत्यस्य अपवादभूतं सूत्रं वयं दृष्टवन्तः पुनः इको यणचि यत् पठितवन्तः तस्य अपवादः आगच्छति इदानीम् एतद् अस्माभिः पठितम् एतस्य अपवादः कः इति अनन्तरं पठामः चेत् चर्चयामः अस्तु इदानीं प्रसङ्गं किमिति आम् तर्हि आम् स्थाने अन्तरतमः इत्यत्रापि द्रष्टुम् अर्हामः स्थाने पुनः अन्तरतमः क्वचित् एतत् लिखितं क्वचित् न लिखितम् अस्तु एतत् सूत्रम् अस्माभिः पठितं खलु यदा बहुना प्रसङ्गः भवति चेत् सदृशतमः आदेशः करणीयः किन्तु अस्य सूत्रस्य स्वरूपं पश्यामः चेत् अत्र स्थाने इत्यत्रापि एतत् स्थाने इति पदम् अस्ति खलु अत्रापि अन्ते एकारः अतः पदान्त एङ् वर्तते पुनः अत् परे अस्ति अस्तु अतः द्वयोः स्थाने किं भविष्यति पूर्वरूपं भविष्यति एकारः केन सूत्रेण अनेनैव आम् अतः सूत्रस्वरूपे वयं सङ्घटय्य द्रष्टुम् अर्हामः एकारः भवति चेत् स्थानेन्तरतमः एकं तु रूपम् एवं लेखितुं शक्यते स्थानेन्तरतमः क्वचित् एतदपि लिखितं दृश्यते क्वचित् च एवमपि लिखितं दृश्यते स्थाने अन्तरतमः अस्तु सम्यक् उक्तं सम्यक् अस्ति खलु आं वदन्तु अत्र स्थाने उपरि लिखितमस्ति स्थाने अन्तरतमः
हाँ अधः यत् लिखितमस्ति स्थाने ये एक वर्णानुसार तो नीचे वाला होगा लिंग पदांत से और ऊपर वाला भी होगा लिंग पदांत। हाँ, दोनों जगह पर एंगा पदांतादति लगा है, किंतु एक जगह पर हमने ये अवग्रह लगाया है और एक जगह पे नहीं लगाया है। इसको आप लगा भी सकते हैं, नहीं भी लगा सकते। नहीं लगाएंगे तो भी शुद्ध कहा जाएगा और लगाएंगे तो भी शुद्ध कहा जाएगा। किंतु अस्य प्रयोगः एतदर्थं क्रियते यत् अस्माकं स्पष्ट ज्ञानं भवतु यत् अत्र पूर्वरूपं जातमस्ति। इसलिए लगाते हैं हम बस इसको। अस्तु हाँ यत्र दीर्घसन्धि अस्माभिः क्रियते हाँ केनचित् अवग्रहः योज्यते। कुत्र दीर्घे दीर्घे विधानं न दृश्यते, किन्तु दीर्घे तथा आम् कदाचित् एतत् किम् अस्ति, यत्रापि भवन्तः पररूपं कृतवन्तः खलु तत्रापि अकारस्य स्थाने योजयितुं शक्यते, किन्तु प्रामाणिकं विधानं यत् बहुत्र दृश्यते तत् पूर्वरूपाय एव अवग्रहस्य प्रयोगः अस्माभिः एवं सार्वत्रिकरूपेण दृश्यते। किन्तु ये प्रयोगं कुर्वन्ति तेषाम् अशुद्धं नास्ति इति न वक्तव्यं, किन्तु यत्र कुत्रापि एकादेशः जातः तत्र अकारं दर्शयितुं वयम् एतस्य प्रयोगं कर्तुं शक्नुमः। एतदेव अस्ति अस्य अर्थः केवलम्। अत्र अकारः आसीत् किन्तु इदानीं नास्ति, एतद् भवति अवग्रहस्य अर्थः। अस्तु, किं कश्चन अन्यः प्रश्नः आसीत् शेखरजी? प्रश्नः समाप्तः। अस्तु तर्हि अग्रे चलामः। एङ्गापदान्तादति इति सूत्रम् अस्माकं जातं। पूर्वरूपस्य सूत्रमिदमासीत्। पूर्वरूपविधायकमपि प्रायः एकमेव सूत्रम्। इदानीं प्रकृतिभावस्य प्रकरणम् आरभते। आम् किमिति? आम् विष्णु जातं खलु, भवान् स्वयमेव वदतु। विष्णु अस्ति, अव अस्ति, अत्र अन्तिमः वर्णः कः? ओकारः। पदान्त एङ् अस्ति वा? अत्र अत् अस्ति वा? पदान्त एङ्, पदान्तात् एङ्गात् अति परे किं रूपं भविष्यति? एङ्गापदान्तादति पूर्वरूपं भवति। अतः विष्णोः, मया दर्शितं खलु, विष्णोः अथवा विष्णो अव इत्यत्रैव अवग्रहः अपि योजयितुं शक्यते। अस्तु अग्रे चलामः। इदानीं प्रकृतिभावस्य प्रकरणम् आरभते। अस्तु, प्रकृतिभावस्य प्रकरणम् आरभते। तत्र सूत्रमस्ति सर्वत्र विभाषा गो इति प्रथमं सूत्रमस्ति अस्माकं। विभाषा गो। अस्तु, सर्वत्र विभाषा गो इति सूत्रमस्ति। अत्र पदत्रयं स्पष्टतया दृश्यते अस्माभिः। सर्वत्र इति एकं पदं, विभाषा इति अपरं पदं, पुनः गो इति तृतीयं पदं। विभाषा इति वयं वा इति चर्चितवन्तः खलु, वा इति विकल्पबोधकं पदं भवति। अस्तु, वा इत्यस्यैव समानार्थकः भवति विभाषा इति। विकल्पं वदामः, विभाषा वदामः, वा वदामः, तत् सर्वं समानमेव। अस्य कृते विकल्प इति वक्तुं शक्यते। अस्य आम्, अन्यतरस्याम् अपि वक्तुं शक्यते। बहवः शब्दाः सन्ति, अतः सर्वेषामपि कः अर्थः भवति सामान्येन? एकवारं प्रवृत्तिः, एकवारम् अप्रवृत्तिः इति मया उक्तम् आसीत् विकल्पस्य अर्थः। अतः किमिति? गोः। सर्वत्र विभाषा गोः। आम्, विसर्गः अस्ति। तर्हि अत्र पदत्रयम् अस्ति अस्माकं पार्श्वे। सर्वत्र इति पदेन अत्र सर्वत्र इत्युक्ते शब्दानां प्रवृत्तेः स्थानद्वयं कल्पितम् अस्ति सामान्येन। इह लोकः पुनः वेदश्च। वेदे प्रक्रिया भिन्ना भवति, लोके च शब्दव्यवहारस्य प्रक्रिया भिन्ना भवति। किन्तु सर्वत्र यदा उच्यते तर्हि सा प्रक्रिया लोकेऽपि तथैव, वेदेऽपि तथैव।
अतः सर्वत्र पदेन सर्वत्र इति सप्तम्यन्तं पदम्, अतः लोके वेदे च इत्यर्थः आयाति सर्वत्र इति पदस्य। अस्तु आम् सर मतलब तो देवपदमस्ति न? हाँ, किन्तु त्रल प्रत्ययः अस्ति खलु, अत्र सप्तम्यास् त्रल अस्ति खलु, अतः सप्तम्याः अर्थः आयाति खलु अत्र। अतः लोके वेदे च। अस्तु, लेखितुं शक्यते लोके वेदे च इत्यर्थः अस्य आगतः। पुनः विभाषा अस्ति, पुनः गोः अस्ति। इदानीं विकल्पेन किमपि कार्यं भवति गोः इत्यस्य। अस्तु, पश्यामः किं कार्यं भवति। गोः इति विभाषा इति प्रथमा एकवचनान्तं, पुनः गोः इति पंचम्यन्तं षष्ठ्यन्तं रूपम् अस्ति। पंचम्याम् अपि तदेव रूपं, षष्ठ्याम् अपि तदेव रूपम्, अतः अत्र षष्ठ्यन्तं रूपम् अस्ति गोः इति। पुनः अत्र एङ्गपदान्तादति इति अस्माभिः पठितम् इदानीमेव। सर्वत्र विभाषा गो इत्यस्य संख्या अस्ति 122। अस्तु, 112 अत्र एतत् अशुद्धं लिखितं खलु, अत्र अशुद्धं लिखितं वा? 112 पश्यामः। 6112 आम्, 22 एव अस्ति। पञ्चमाध्यायस्य द्वितीयपादः इदम्। प्रथमपादस्य अस्ति। आम्, पश्यामः एतत् 12 सूत्रं किमपि भिन्नम् अस्ति। सर्वत्र विभाषा गो, एतस्य संख्याभेदः यद्यपि, किन्तु एतदेव अस्ति। अस्तु, 22 एव अस्ति, 12 नास्ति, यतोहि ततः पूर्वम् अन्यानि अपि सूत्राणि सन्ति। अस्तु, पुनः अत्र एङ्गः पदान्तादति, एङ्गः पदान्तादति इति सूत्रं वयं पठितवन्तः खलु इदानीमेव। ततः पदान्तात् इत्यस्य अनुवृत्तिः आयाति। कस्मात् सूत्रात्? एङ्गः पदान्तादति इति सूत्रात्। अस्तु, पदान्तात् इति अनुवर्तते। पदान्तात् इति पदम् आयाति, किन्तु अस्माभिः चर्चितम् आसीत् खलु यादृशः अर्थः अपेक्षितः भवति तथा विभक्ति विपरिणामः अस्माभिः क्रियते। अतः पदान्तात् इत्यस्य पदान्तस्य इति रूपं भवति, षष्ठ्यन्तं रूपम् पदान्तस्य। पदान्तात् इति यत् पदम् अनुवर्तते एङ्गः पदान्तादति इत्यनेन, तस्य पदान्तस्य इति विपरिणामः भवति, विभक्ति विपरिणामः। अस्तु, तर्हि पदान्तस्य गो शब्दस्य विकल्पेन सर्वत्र किमपि कार्यं भवति। अस्तु, अत्र एङ्गः अपि भवति, एङ्गः इत्यपि अनुवर्तते एङ्गः पदान्तादति इत्यतः। पदान्तादति सम्पूर्णमेव सूत्रम् अनुवर्तते अत्र। अस्तु, एङ्गः पदान्तात् इति पदं केवलं पदान्तस्य इति रूपेण विपरिणमते, अन्यत् सर्वं तद्वदेव भवति। एङ्गः पदान्तस्य अति। अस्तु, अस्य अन्वयं द्रक्ष्यामः। पुनः प्रकृत्या पादम् अव्यपरे इति सूत्रम् अस्ति किमपि। अस्य संख्यां पश्यामः। प्रकृत्या पादमव्यपरे इत्यतः प्रकृत्या इत्यस्य अनुवृत्तिः आयाति, अतः एव अत्र प्रकृतिभावः भवति। कस्यचित् पार्श्वे अष्टाध्यायी अस्ति चेत् तावत् पश्यन्तु। प्रकृत्या पादमव्यपरे, प्रकृत्या पादमव्यपरे इति सूत्रात् प्रकृत्या इत्यस्य अनुवृत्तिः आयाति। अस्तु, एतत् पदं नानुवर्तते, प्रकृत्या इत्यस्य अनुवृत्तिः आयाति। अतः एतदेव अनुवृत्तं प्रकृत्या इति पदम् अत्र आदेशबोधकं भवति। आदेशबोधकं भवति।
पुनः कति पदानि आगतानि पश्यामः। एङ्गः इत्यपि पञ्च एतत् पञ्चम्यन्तम् एव भवतु, पञ्चम्यर्थः एव, यतोहि गोशब्दात् परे इति वक्तव्यं। गोशब्दस्य अथवा एङन्तस्य गोशब्दस्य इत्यपि कर्तुं शक्नुमः, अथवा एङन्त गोशब्दात् परे यदा अत् भवति तदा एषः अपि अर्थः अस्माभिः कर्तुं शक्यते। अतः एङन्तस्य आम् गोः अस्ति शब्दरूपस्य एकवचनमस्ति न? एतद् रूपं चालयन्तु। कथं भवति? गोः गवोः गवां भवति खलु, भवति खलु एकवचने, षष्ठी एकवचने, पंचमी एकवचने च गो इति रूपं भवति। अतः पंचमी एकवचनान्तमपि स्वीकर्तुं शक्यते। एङः इति पञ्चम्यन्तम् अस्ति चेत् पञ्चम्यन्तमेव स्वीकुर्मः, अतः विशेष्य विशेषणभावः। अत्र षष्ठी स्वीकरणीया चेत् अत्रापि षष्ठी स्वीकरणीया, यतोहि उभयत्र समानं रूपं भवति खलु। अतः एङन्त गोशब्दस्य अतिपरे, एङन्त गोशब्दस्य इति प्रथमः अंशः, पुनः अतिपरे इति द्वितीयः अंशः। अति इति सप्तम्यन्तं पदमस्ति, वयम् एङं पदान्तादति इत्यत्र दृष्टवन्तः। अतः अतिपरे इति रूपं इति तस्य अर्थः भवति। अतः पदान्तः अपि भवतु, पदान्तस्य एङन्त गोशब्दस्य, यदि पदान्तात् कुर्मः चेत् पदान्तात् अपि भवितुम् अर्हति। पश्यामः, एतस्य एकक्षणम् अहम् अन्वयं दर्शयामि। एतस्य एवम् आगतं, पदान्तात् एङः गोः पुनः अति अस्ति, अतः अतिपरे लेखितुं शक्यते। द्वयोः स्थाने प्रकृतिभावः भवति, प्रकृत्या इति पदमस्ति। अस्तु, प्रकृत्या पादमव्यपरे इत्यतः प्रकृत्या इति पदमागतमासीत्। अतः यदि अस्य पदान्तस्य इत्यपि कुर्वन्ति, पुनः एङः इति षष्ठी विभक्तौ अपि तद्वदेव, गोः इति षष्ठी विभक्ते अपि तद्वदेव। अतः पदान्तात् एङः, अत्र पश्यन्तु, एतद् यदि कुर्मः पञ्चम्यन्तं, तर्हि एतत् परे कस्य स्थाने भवतु इति स्पष्टं न भवति। गोशब्दात् अत् परे कस्य स्थाने प्रकृतिभावः भवतु, अथवा प्रकृतिभावः चेत् प्रकृतिभावः, चिन्ता नास्ति, तथापि कर्तुं शक्यते। इत्युक्ते यदा गोशब्दः भवति, अत्र गोशब्दः भवति, तत्र कंडीशन् द्वयं दत्तम्, एकम् एतत्, पुनः द्वितीयम् एतत्। अयं गोशब्दः एङन्तः अपि भवतु, अस्तु, एङन्तः अपि भवतु, पुनः पदान्तात् अस्ति, पदान्तोऽपि भवतु, अस्तु। यदा गोशब्दः एङन्तोऽपि भवति, पदान्तोऽपि भवति, तदा यदि अत् परे अस्ति चेत् प्रकृतिभावः भवति। प्रकृतिभावः इत्युक्ते तत्र सन्धिकार्यं न भवति, यथा रूपम् आसीत् तथावत् एव तत् तिष्ठति इत्येव प्रकृतिभावः इत्युच्यते। यथा प्रकृत्या तद् अस्ति विच्छिन्नं रूपं, तथैव तद् रूपं स्थास्यति। अस्य उदाहरणं पश्यामः चेत् स्पष्टं भविष्यति। गो अग्रम इति अस्ति, अग्रम, अत्र गो इति पदमस्ति, अत्र पदान्त एङ् वर्तते, अस्तु, एङ् वर्तते अत्र अन्ते अस्ति खलु, पदान्तोऽपि अस्ति, अतः पदान्तोऽपि अस्ति, एङ् अपि अस्ति, पुनः गोशब्दः अपि वर्तते अयम्, अस्तु। तर्हि पुनः अनन्तरम् अत् अपि अस्ति, अतः द्वयोः स्थाने प्रकृतिभावः भविष्यति, अर्थात् अत्र सन्धिकार्यं न भविष्यति, अस्तु। एकं तु रूपम् एतत् सर्वत्र विभाषा गो इत्यनेन। पुनः एकं यत् वयं पठितवन्तः पूर्वम्, एङ्गः पदान्तादति, पदान्तात् एङ्गो अतिपरे पूर्वरूपम् एकादेशः, तदपि सूत्रम् अत्र प्रवर्तते, यतोहि सर्वत्र विभाषा गो, प्रकृतिभावः विकल्पेन भवति खलु।
अतः एकस्मिन् पक्षे प्रकृतिभावः अपि भविष्यति, पुनः अपरस्मिन् पक्षे पदान्तात् एङ्गः अत् परे अस्ति चेत् पूर्वरूपम् अपि भविष्यति। तर्हि अत्र पूर्वरूपं कुर्मः चेत् किं रूपम् आगच्छति? गो पुनः अग्रम्। अस्तु, एतदपि रूपम् अस्य भवति। एतत् रूपं केन सूत्रेण? पूर्वरूपम् एङ्गः पदान्तादति, पुनः प्रकृतिभावः केन? सर्वत्र विभाषा गो। यदा गो शब्दः पदान्तः भवति, एङन्तोऽपि भवति, पुनः गो शब्दः भवति इत्युक्ते तदा अत् परे प्रकृतिभावः भवति इति अतिरिक्तं विधानम् अस्ति। किन्तु अनेन विकल्पेन विधानं क्रियते, अतः यत् प्राप्तं तदपि भवति। एतस्य एकम् इतोपि रूपं भवति, तद्वयम् अग्रे चर्चयिष्यामः। अस्तु, पुनः सर्वत्र विभाषा गो इत्यस्य प्रत्युदाहरणम् अपि चर्चयिष्यते, येन अस्य स्वरूपम् इतोपि स्पष्टं भविष्यति। अस्तु, अद्य प्रायः समयः समाप्तः। श्वस्तन्यां कक्षायां वयम् एतत् चर्चयिष्यामः। इदानीं प्रश्नः अस्ति चेत् पृच्छन्तु। आम्, श्वः रविवासरः क्षन्तव्यः, परश्वः मिलामः।